ईशावास्यमिदं सर्वं यत्किञ्च जगत्यां जगत् तेन त्यक्तेन भुञ्जीथा मा गृधः कस्य स्विद्धनम्। नमस्कारः श्रोतारः, सप्रणामम् इह संस्कृत साप्ताहिकी कार्यक्रमे भवतां सर्वेषां स्वागतं समाचरामि। इयमहं लता, कार्यक्रमस्य उद्घोषिका। श्रोतारः, अस्माभिः सततं स्वात्मनः समुत्कर्षाय प्रयतितव्यम्। धर्मग्रन्थेषु इत्येषा सर्वत्रैव सुशिक्षा वर्णिता अस्ति। साम्प्रतं तावत् स्वात्मनः समुत्कर्षार्थं कीदृगाचारः अस्माभिः पालनीयः अस्ति तदत्र जानीमः। कार्यक्रमस्य शुभारम्भं च कुर्मः। आयान्तु सर्वादौ तावत् अवश्यम् आचरणीयं सुभाषितं शृणुमः। प्रस्तुतकर्ता अस्ति डॉक्टर रूपलाल शर्मा। पापानि वारयति योजयते हिताय गुह्यं निगूहति गुणान् प्रकटीकरोति आपद्गतं च न जहाति ददाति काले सन्मित्रलक्षणमिदं प्रवदन्ति संतः। अर्थात जो पाप कर्मों से हटाकर हित कर्मों में लगाता है, गुप्त रखने योग्य बातों को छिपाकर गुणों को प्रकट करता है, विपत्ति के समय जो सहयोग करता है, संतों ने यही सन्मित्र के लक्षण बतलाए हैं। संस्कृत समाराधकाः श्रोतारः, संस्कृत संगीतरसे प्रीतिं सन्धारयद्भ्यः श्रोतृवृन्देभ्यः इदानीं प्रसङ्गं प्रस्तौमः। चलामस्तावत् नरेन्द्र दत्त सीमवालं प्रति। ध्येयं वदन्ति शिवमेव हि केचिदन्ये शक्तिं गणेशमपरे तु दिवाकरं वै रूपैस्तु तैरपि विभासि यतस्त्वमेव तस्मात् त्वमेव शरणं मम दीनबन्धो। सन्दृश्यते न किल कोऽपि सहायको मे तस्मात् त्वमेव शरणं मम दीनबन्धो। दुर्वासना मम सदा परिकर्षयन्ति चित्तं शरीरमपि रोगगणा दहन्ति सञ्जीवनं च परहस्तगतं सदैव तस्मात् त्वमेव शरणं मम दीनबन्धो। तस्मात् त्वमेव शरणं मम दीनबन्धो। श्रोतारः, इदानीं भवन्तः जागतिकीं गतिविधिं श्रोतुं प्रतीक्षन्ते। अस्तु,
जानीमः काः जगद्घटनाः जगति नूतनताम् आपादयन्ति। सरामः तावत् साप्ताहिकवार्ता प्रभागं प्रति। साप्ताहिकवार्ताः संकलय्य प्रस्तौति डॉक्टर सुषमा कुमारी। प्रधानमन्त्री नरेन्द्र मोदी उत्तरप्रदेशे लखनऊ नगरे प्रवर्तमान वर्षाय प्रदेशस्य वैश्विक निवेशक सम्मेलनं समुद्घाटितवान्। त्रिपुरा राज्ये विधानसभा निर्वाचनानां प्रचाराभियानं चरमस्तरे प्रचलति। तत्र निर्वाचनात् प्राक् केन्द्रीय सशस्त्र आरक्षिबलानि नियोजितानि सन्ति। भारतीय अंतरिक्ष अनुसंधान संघटनेन इसरो इत्यनेन श्रीहरिकोटातः लघु उपग्रह प्रक्षेपण यानस्य SSLV रॉकेट D2 इत्यस्य सफलं परीक्षणं विहितम्। तुर्कीये सीरियायां च समायातेन भीषण भूकम्पेन 21,000 जनाः मृत्युमुपगताः। तत्र ध्वंसित अवशेषेषु मृतकानां संख्या विवर्धयिष्यति इत्याशंक्यते। तृतीय खेलो इंडिया शैत्य क्रीडानां प्रारम्भः जम्मूकश्मीरतः प्रारब्धः। साप्ताहिकवार्ताभिः एतदपि सिद्धमेव यत् सम्पूर्णेऽपि विश्वे भारतीयानां कीर्तिः प्रसरति। तावत् संस्कृत जगति तु भारतस्य कीर्तिप्रसारकाः संस्कृत विद्वांसः एव खलु विराजन्ते। तेषु एव विद्वत्सु अन्यतमः विद्वान् प्रोफेसर रामसेवकः दुबे अद्य कार्यक्रमस्य अग्रिमे ज्ञानविज्ञानाख्ये प्रभागे अतिथित्वेन समुपस्थितः अस्ति। आयान्तो संस्कृत सम्बद्धान् भवतः विचारान् शृणुमः। भवता सह संवादं समाचरति सुरेश चन्द्रः शर्मा। अद्य आकाशवाण्याम् अस्माभिः सह समुपस्थिताः सन्ति वेदान्त शास्त्रज्ञाः नैकैः पुरस्कारैः सभाजिताः जयपुरस्थस्य जगद्गुरु रामानन्दाचार्य राजस्थान संस्कृत विश्वविद्यालयस्य कुलपति पदासीनाः मान्याः प्रोफेसर राम सेवक दुबे वर्याः। दुबे महाभागानां हार्दिकम् अभिनन्दनं स्वागतं च करोमि। आकाशवाण्याः सर्वेषां श्रोतॄणां कृते मम नमस्काराः। मान्यवर्याः, कार्यक्रमस्य एतस्य प्रारम्भिके अंशे प्रश्नः यत् यथा सर्वे जानन्ति यत् एषा संस्कृत भाषा समेषां भाषाणां जननी दैवभाषारूपेण पूज्यते च। अतः एतस्याः दैवभाषायाः संस्कृतभाषायाः अभ्युदयाय प्रचाराय प्रसाराय च अस्माभिः किं करणीयं तद्विषये कृपया ज्ञापयन्तु। समीचीनं ते प्रश्नः। सम्प्रति संस्कृत भाषायाः अभ्युदयाय प्रचाराय प्रसाराय किं करणीयम् अस्माभिः, अथ च संस्कृत भाषायां ये शास्त्राणि सन्ति तेषां लोकोपकाराय कथम् उपयोगः भूयात् इदमपि विचारणीयं वर्तते। अस्य कृतेऽपि अस्माकं संस्कृत समुपासकानाम् अति महत्वपूर्णं दायित्वं वर्तते। अतश्च सर्वैरस्माभिः संस्कृत भाषायाम् एव सदा वार्ताकार्या बालकेषु युवकेषु च इयं प्रेरणा दातव्या यत् ते संस्कृत साहित्यं पठन्तु, संस्कृत भाषायाम् आकाशवाणिना प्रसारिताः वार्ताः शृण्वन्तु, तथा च विद्यालयेषु सततम् अस्य विषये शिक्षकाणां सहयोगं प्राप्नुवन्तु। महोदयाः, सम्प्रति प्रश्नः यत् भवन्तः तु वेदान्तशास्त्रज्ञाः, वेदान्तक्षेत्रे भवद्भिः नैके उपलब्धयः अपि समधिगताः सन्ति। सम्प्रति ज्ञातुमिच्छामः यत् वेदान्तः किं भवति, तस्य माहात्म्यं किम्? वस्तुतस्तु संस्कृत वाङ्मये यद्यपि बहूनि शास्त्राणि सन्ति, परन्तु वेदांत शास्त्रस्य तावत् अनिर्वचनीयं माहात्म्यं वर्तते। तत्र एका जिज्ञासा भवति यत् किं तावत् वेदान्तोनाम्? अत्र आचार्यः वदति वेदान्तोनाम् उपनिषत् प्रमाणं शारीरिक सूत्रादीनि च, अर्थात् सर्वाः उपनिषदः तथा च वादरायणाचार्य कृतानि सर्वाणि ब्रह्मसूत्राणि, अथ च महाभारतस्य युद्धे रणक्षेत्रे यदा अर्जुनः व्यामोहं गतः तदा भगवता श्रीकृष्णेन उपदिष्टं गीताशास्त्रम्। अस्य शास्त्रवाङ्मयस्य प्रस्थानत्रयीरूपेण प्रसिद्धिरस्ति। अनेन वेदान्तशास्त्रेण जनानां दुःखनिवृत्तिर् तथा भगवतः श्रीरामस्य शरणागतिः भवति। मानवजीवनस्य इदमेव परमं लक्ष्यं मनीषिणः वदन्ति।
अस्तु महोदयाः, सम्प्रति ज्ञातुमिच्छामः यत् भवतां विश्वविद्यालये वेदान्तशास्त्रः कथं केन प्रकारेण च पाठ्यते, अद्वैत विशिष्टाद्वैत इत्यादि विषयाणाम् अध्यापन विषये कृपया ज्ञापयन्तु। सम्प्रति जगद्गुरु रामानन्दाचार्य राजस्थान संस्कृत विश्वविद्यालयेऽपि संस्कृत भाषायाः प्रचाराय प्रसाराय सर्वे आचार्याः सन्नद्धाः। अस्मिन् विश्वविद्यालयेऽपि वेदान्त विभागः वर्तते। तस्मिन् विभागे अद्वैत विशिष्टाद्वैत अथ च सांख्योगमीमांसादि द्वादश दर्शनानां शिक्षा दीयते। आचार्याः डॉक्टर महेश शर्माणः अस्य दर्शन विभागस्य अध्यक्षाः वर्तन्ते। ते तु अहर्निशं संस्कृत भाषायाः अथ च वेदान्त शास्त्रस्य प्रचाराय प्रसाराय सन्नद्धः। महान् आमोदस्य विषयोऽयं यत् खलु दर्शन विभागेन अस्मिन्नेव मासान्ते एका त्रिदिवसीया राष्ट्रिया संगोष्ठी आयोजितमस्ति। तत्र देशतः विदेशतः वा बहवः आचार्याः समागमिष्यन्ति। तथा वेदान्त शास्त्रे जगद्गुरु रामानन्दाचार्यस्य दर्शन संसारः इति विषयमधिकृत्य विदुषां सम्मेलनं तथा च व्याख्यानानाम् आयोजनम् अथ च शोधपत्राणां वाचनं भविष्यति। अनेनापि संस्कृत भाषायाः प्रचारः प्रसारः भविष्यति। महाभागाः, कार्यक्रमस्य एतस्य अन्तिमे अंशे प्रश्नः यत् सामान्यजनेभ्यः विशेषतः युवछात्रेभ्यः भवतां सन्देशः उपदेशो वा कः, येन सारल्येन धर्मपालने समर्थाः भवितुं शक्नुमः। छात्राणां कृते अस्माकं सन्देशः उपदेशो वा एवमेवास्ति यत् भारतस्य प्रतिष्ठे द्वे संस्कृतं संस्कृतिस्तथा। संस्कृत भाषा ज्ञानं विना आत्मज्ञानं नैव भवितुमर्हति। भारतदेशस्यापि ज्ञानं नैव भवितुं शक्यते। भारतस्य सनातन धर्मस्य विषयेऽपि नैव ज्ञातुं शक्यते। अतश्च स्वस्य विषये स्वस्य देशस्य विषये धर्मस्य धर्माधर्मस्य वा विषये यदि कश्चित् ज्ञातुमिच्छति तत्तु संस्कृतेन विना न संभवति। अतश्च संस्कृताध्ययनम् अवश्यमेव विधेयम्। जयतु संस्कृतम्, जयतु भारतम्। मान्यवर्याः, संस्कृत भाषायाः विशेषतः वेदान्त शास्त्र विषये ख्यापितैः भवद्वचनैः वयं धन्याः। भवच्चरणयोः अभिनन्दन कुसुमाञ्जलिं समर्पयामः। एतस्मै संवादाय पौनः पुन्येन वारं वारं हार्दाः धन्यवादाः, सादरं प्रणामाः। आकाशवाण्याः सर्वेषां श्रोतॄणां देशस्य संस्कृतानुरागिणां भवतां कृतेऽपि जगद्गुरु रामानन्दाचार्य राजस्थान संस्कृत विश्वविद्यालयस्य अयं कुलपतिः नाम्ना प्रोफेसर रामसेवक दुबे भूयो भूयः प्रणमति। श्रोतारः, साम्प्रतम् अग्रिमे संस्कृत दिग्दर्शन प्रभागे सद्यः समाचर्यमाणे क्रियाकलाप विषये जानीमः। तदर्थं चलामः पुरुषोत्तम शर्माणं प्रति। गुरुवासरे तिरुपति स्थिते राष्ट्रिय संस्कृत विश्वविद्यालये धर्मः संस्कृत साहित्यम् इति विषयम् अवलम्ब्य एकदिवसीयः राष्ट्रिय संस्कृत परिसंवाद कार्यक्रमः आयोजितः। अयं कार्यक्रमः नवदिल्ल्याः साहित्य अकादम्याः तिरुपति स्थितस्य राष्ट्रिय संस्कृत विश्वविद्यालयस्य च संयुक्त तत्त्वावधाने आयोजितः। नई दिल्ली स्थितस्य जामिया मिल्लिया इस्लामिया विश्वविद्यालयस्य संस्कृत विभागेन उज्जैनस्थेन महर्षि सान्दीपनि राष्ट्रिय वेद विद्या प्रतिष्ठानेन च त्रिदिवसीया अखिल भारतीया वैदिक संगोष्ठी आयोज्यते। वैदिक वाङ्मये राष्ट्रिय एकता विश्वबन्धुत्वं चेति विषयम् अवलम्ब्य प्रचाल्यमाना एषा संगोष्ठी रविवासरे पूर्णा भविष्यति। द्वितीयः राष्ट्रिय संस्कृत चलच्चित्र महोत्सवः राजस्थानस्य जयपुर नगरे आयोजयिष्यति। अयं महोत्सवः अस्य मासस्य 18-19 दिने च भविष्यति। उत्तराखण्ड संस्कृत अकादम्या मार्च मासे अखिल भारतीयं संस्कृत शोध सम्मेलनम् आयोजयिष्यते। एतदर्थं शोधपत्र प्रेषणस्य अन्तिमावधिः अस्य मासस्य 27 दिनाङ्को वर्तते। श्रोतृवृन्दाः, अग्रे बालवल्लरी क्रमस्य प्रस्तुतेः कालः अस्ति। तर्हि डॉक्टर साधना शर्मा अत्र एकां नीतिप्रदां कथां श्रावयति। बालः, इदानीम् अहं सिंहशशकयोः कथां श्रावयामि। एकस्मिन् वने
अतीव दुष्टः सिंहः वसति स्म। सः प्रतिदिनम् अनेकानां पशूनां वधं करोति स्म। तस्य ईदृशेन व्यवहारेण सर्वेऽपि पशवः दुःखिताः आसन्। एकदा सर्वे पशवः मिलित्वा सिंहम् उपागच्छन् अवदन् च, हे राजन्, त्वं किमर्थं प्रतिदिनम् अनेकान् पशून् मारयसि? एवं तु अस्माकं विनाशः शीघ्रं भविष्यति। तदा त्वमपि क्षुधा पीडितो भूत्वा नक्ष्यसि। तव भोजनाय प्रतिदिनम् एकः पशुः तव समीपं स्वयमेव आगमिष्यति। तं खादित्वा प्रसन्नो भव। इदं श्रुत्वा सिंहः प्रत्यवदत्, एवमस्तु। तदा प्रतिदिनम् एकः पशुः तस्य भोजनार्थं गच्छति स्म। एकदा एकस्य शशकस्य वारम् आगच्छत्। सः मार्गे चिन्तयन् सिंहस्य समीपे विलम्बेन सम्प्राप्नोति। अनेन सिंहः क्रुद्धः जातः। कारणं पृष्टे सति शशकः अवोचत्, हे वनराज, क्रोधं न कुरु। मार्गे एकः अन्यः सिंहः अमिलत्। सः अकथयत्, अहं युष्माकं नृपः अस्मि, अतः त्वं मम भोजनं भव। तदा सः शशकः तम् एकं कूपम् अनयत्। सिंहः उच्चैः उक्तवान्, कुत्र सः दुष्टः? कूपे स्वप्रतिबिम्बम् अन्यं सिंहं मत्वा मारयितुं कूपे अकूर्दत, मृतश्च। तैव बुद्धिबलेन किमपि कर्तुं शक्यते। इदानीम् एकं भारतं श्रेष्ठं भारतम् इत्याख्ये प्रभागे भाषात्रये पञ्चवाक्यानि शिक्षयति मुदिता वेतालः। प्रथमं वाक्यमस्ति, ऋग्वेदः जगतः प्राचीनतमः ग्रन्थः विद्यते। पहला वाक्य है, ऋग्वेद विश्व का सबसे प्राचीनतम ग्रंथ है। बंगाली में ऋग्वेद विश्वेर प्राचीनतम ग्रंथो। द्वितीयं वाक्यमस्ति, ऋग्वेदस्य विभाजनं द्विधा प्राप्यते। दूसरा वाक्य है, ऋग्वेद का विभाजन दो रूपों में प्राप्त होता है। बंगाली में ऋग्वेद दूटी रूपे विभक्तो। तृतीयं वाक्यमस्ति, मंडलक्रमे अथ च अष्टकक्रमे ऋग्वेदः प्राप्यते। तीसरा वाक्य है, मंडल क्रम में और अष्टक क्रम में ऋग्वेद प्राप्त होता है। बंगाली में मोण्डोलक्रोमे और अष्टोपक्रोमे ऋग्वेद प्राप्तो। चतुर्थं वाक्यमस्ति, मंडल क्रमे 10 मंडलानि प्राप्यन्ते। चौथा वाक्य है, मंडल क्रम में 10 मंडल प्राप्त होते हैं। बंगाली में मोण्डोलक्रोमे 2 मोण्डलो प्राप्तो। पंचमं वाक्यमस्ति, अष्टक क्रमे 8 अष्टकाः प्राप्यन्ते। पांचवा वाक्य है, अष्टक क्रम में 8 अष्टक प्राप्त होते हैं। बंगाली में ओष्टोपक्रोमे ओष्टो प्राप्तो। धन्यवादाः। श्रोतारः, इतिहासः अस्माकं गौरवत्वेन भवति। एतस्य गौरवस्य महत्ता प्रतिपादकाः इतिहासकाराः अभूवन्, येषां महान् श्रमः अद्य अस्मान् गौरवं प्रापयति। तेषाम् अभिज्ञानम् अपि अस्माकं कर्तव्यं भवेत् इति धिया एव सृष्टः अस्ति अग्रिमः आन्वीक्षिकी प्रभागः। सरामः तावत् गतसप्ताहे इतिहासे घटितान् कतिपय घटनाक्रमान् ज्ञातुम्। 18 शताब्द्याः 97तमे वर्षीये फरवरी मासस्य 8 दिनाङ्के भारतरत्नेन सम्मानितः भारतस्य तृतीयः राष्ट्रपतिः डॉक्टर जाकिर हुसैन वर्यः जन्म लेभे। सः प्रसिद्धः शिक्षाविद् आसीत्। श्रोतृवृन्दाः, कार्यक्रमस्य इदानीम् अवसानवेला समापन्ना। कार्यक्रमस्य विषये स्वीय प्रतिक्रियाः अवश्यं प्रेषयन्तु भवन्तः। तदर्थम् अस्माकम् ईमेल सङ्केतं सन्धारयन्तु। ईमेल सङ्केतः अस्ति sanskritasaptahiki@gmail.com। इदानीम् अत्रैव विरामं घोषयामः। आगामि सप्ताहे पुनरागमिष्यामः। तावत् नमो नमः।